अद्य त्विष्टः क्रतुरयं यद्भवानागतो गृहान्। एतादृशाः मंचस्थाः महानुभावाः अत्र विराजन्ते। तेषां स्वागताय परिचय प्रदानाय च अहं महानगर शिक्षण प्रमुखं तथा विकिपीडिया यस्य दायित्वं निर्वहति श्री भाविन पाठक महोदयः, अहं तम् आह्वयामि अतिथीनां स्वागताय परिचय प्रदानाय च। नमो नमः। अत्र सर्वेषां स्वागतमस्ति। प्रप्रथमम् अत्र मम दक्षिणतः तृतीयः ये उपविष्टाः सन्ति ते अस्माकं कार्यक्रमस्य विशिष्ट अतिथयः मान्य श्री भाग्येश झा महोदयाः। एते गुजरात सर्वकारस्य युवा सांस्कृतिक विभागस्य सचिवरूपेण कार्यं कुर्वन् अस्ति। एतेषां मार्गदर्शनेन अनेकेषु कार्यक्रमेषु यथा चेस, संगीत, नृत्य इत्यादिषु विषयेषु गुजरात राज्येन गिनीस् बुक्स् ऑफ वर्ल्ड रेकॉर्ड मध्ये स्थानं प्राप्तम् अस्ति। एषः कविः, लेखकः च। अनेकाः काव्यसङ्ग्रहाः, अनेकानि पुस्तकानि लिखितानि एतैः। सम्प्रति प्रति रविवासरे वयं नवभारत टाइम्स इति वर्तमानपत्रे एतेषां लेखं पठामः। सदा सर्वदा संस्कृत अध्ययनरतः। यत्र कुत्रापि गच्छति भाषणस्य आरम्भं संस्कृतेन एव करोति इति एतादृशः महोदयस्य संस्कृतप्रेम। एतेषां स्वागतं कर्तुम् अहं श्री वल्लभभाई रामणी महोदयं प्रार्थयामि। श्री वल्लभभाई रामणी महोदयः संस्कृत भारती संस्थायाः न्यासी अस्ति, वित्त विशेषज्ञः अपि अस्ति। मम दक्षिणतः ये द्वितीयः उपविष्टाः सन्ति ते मान्य श्री दिनेश कामत महोदयाः, विज्ञान स्नातकः, मूलतः कर्णाटक प्रान्तस्य। संस्कृत भारत्याः अखिल भारतीय संगठन मंत्री रूपेण एते कार्यं कुर्वन्तः सन्ति। एतेषां स्वागतं कर्तुम् अहं श्री जितेन्द्र महोदयं प्रार्थयामि। जितेन्द्र महोदयः मध्य गुजरातस्य संयोजकरूपेण कार्यं करोति। अत्र ये प्रथमे उपविष्टाः सन्ति ते मान्य डॉक्टर दिनेश अमीन महोदयाः। कार्यक्रमस्य अध्यक्षरूपेण एते विराजमानाः सन्ति। गुजरातस्य प्रथम योग विश्वविद्यालयः अर्थात् लकुलिश विश्वविद्यालयः, एतस्य विद्यालयस्य प्रमुखरूपेण एतेषां कार्यम् अस्ति। तदनु मैनेजिंग डायरेक्टर रूपेण अपि निखरंग एंटरप्राइजेस संस्थायामपि कार्यं कुर्वन्तः सन्ति। तैः पूर्वे भारत विकास परिषदि प्रमुख रूपेण कार्यं कृतं, स्वामी विवेकानंद केन्द्रे अपि कार्यं कृतं, स्वाध्याय परिवारे 18 वर्षाणि यावत् कार्यं कृतं, नेशनल फंड रेजिंग कमिटी भारत विकास परिषदि चेयरमैन रूपेण अपि कार्यं कृतं, राष्ट्र रामकृष्ण समितौ अपि कार्यं कृतं, समुत्कर्ष एकेडमी अत्रापि प्रमुख रूपेण कार्यं कृतम् अस्ति, कालुपुर बैंक वित्तकोशे अपि डायरेक्टर वाइस चेयरमैन इति रूपेण अपि तैः कार्यं कृतम् अस्ति। एतेषां स्वागतं कर्तुम् अहं श्री पंकज शाह महोदयं प्रार्थयामि। पंकज शाह महोदयः संस्कृत भारत्याः न्यासी अस्ति। अस्माभिः पूर्वे चाणक्य इति धारावाहिकं दृष्टं चंद्रप्रकाश द्विवेदी महोदयस्य। एतस्य धारावाहिकस्य एते प्रोड्यूसर् रूपेण कार्यं कृतम् एतैः। मान्य श्री कृष्ण प्रसाद निरोला महोदयः, प्रधानाचार्यः श्री ब्रह्मर्षि संस्कार धाम नडियाद, संस्कृत भारती गुजरात प्रान्तस्य एते अध्यक्षरूपेण कार्यं कुर्वन्तः सन्ति, वैयाकरणाः सन्ति। एतेषां स्वागतं कर्तुम् अहं श्री जयशंकर महोदयं प्रार्थयामि। श्री जयशंकर महोदयः संस्कृत भारत्याः गुजरात प्रान्तस्य प्रान्तमन्त्री रूपेण कार्यं कुर्वन्ति।
अन्ते आगतानां सर्वेषां संस्कृतानुरागिणाम् अहं वाक्पुष्पैः स्वागतं करोमि। धन्यवादः। स्वागत विधेः अनन्तरम् अभियानस्य प्रास्ताविकं प्रस्तौति। प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते इति कथनमनुसृत्य अहम् अस्य संस्कृतलोकचेतना अभियानस्य प्रास्ताविकं कथयितुम् अभियानस्य मुख्य संयोजकं तथा संस्कृत विकिपीडिया इत्यस्य संयोजकं श्री मिहिर भाई उपाध्याय महोदयं प्रार्थये ते आगत्य अभियानस्य प्रास्ताविकं प्रस्तुवन्तु। सर्वेभ्यः नमस्कारः। मंचस्थ महानुभावाः, अत्र उपस्थिताः सर्वेपि संस्कृतानुरागिणः। एप्रिल मासे संस्कृत भारती कार्यालये एका गोष्ठी आसीत्। गोष्ठ्याः विषयः आसीत् वयं डिसेम्बर् मासे नगरे एकं संस्कृत आन्दोलनं कर्तुम् इच्छामः। अर्धं दिनं यावत् चर्चा प्रवृत्ता। अस्माकं संगठनमन्त्रिणा विषयः प्रस्तापितः किं वयं कर्णावती महानगरे अष्टोत्तर 100 शिबिराणि कर्तुं शक्नुमः वा न। किञ्चित् वयं हसितवन्तः, कारणं बहुवर्षेभ्यः अस्माकं परिकल्पना आसीत्, अस्माकं स्वप्नम् आसीत् यत् एतादृशं किमपि भवतु। अस्माभिः चर्चा कृता कथं भविष्यति, शिक्षकाः अष्टोत्तर 100 स्थानानि। महोदयेन उक्तं चिन्ता नास्ति, वयम् अस्माकं ज्येष्ठानां मार्गदर्शनेन कार्यं कुर्मः। अहो आश्चर्यं, साहसे श्रीः प्रतिवसति इति न्यायेन साहसः कृतः, फलं प्राप्तं। समग्र कर्णावती नगरे 200 अधिक स्थानों पर संस्कृत संभाषण निमित्तम आमंत्रणं प्राप्तम्। परिकल्पना आसीत् 108 स्थान करीषु क्या। पुनः विषयागतः विद्यालये पाठनीयं नास्ति। स्कूलनी अंदर तो फटाफट थई जशे, महाविद्यालये पाठनीयं नास्ति। समाजं प्रति गन्तव्यम् अस्ति। समाजः अर्थात् यत्र गृहिण्यः, अभ्यन्तारः, वैद्याः झुपड़पट्टी मध्ये गन्तव्यम् अस्ति। ये इच्छन्ति, लघुबालकाः पठितुम् इच्छन्ति तत्र गन्तव्यम् अस्ति। लघुबालकाः विद्यालये पठन्ति तत्र न, लघुबालकाः सोसाइटी मध्ये पठन्ति तत्र गन्तव्यम् अस्ति। कारणं संस्कृतं जनभाषा भवितुं शक्नोति, संस्कृतम् अहं वक्तुं शक्नोमि इति अनुभवः समाजे आवश्यकः आसीत्। समग्र महानगरस्य कार्यकर्तॄणाम् अतीव उत्साहः, अस्माकं ज्येष्ठानाम् उत्साहः, मार्गदर्शनं। 200 स्थानेषु तु कर्तुं वयम् असमर्थाः। 108 स्थानेषु न्यूनातिन्यूनं 2,000 जनाः पठितवन्तः। 2000 लोकोए 10 दिनेषु प्रशिक्षणं प्राप्तं। तावत् न, 5,000 जनाः एतस्मिन् लोकचेतना अभियाने सम्पर्के आगताः। अर्थात यदि भवन्तः कार्यालये परिस्थितिं पश्यन्ति कार्यकर्तॄणां, ते 4 स्नानं कुर्वन्ति। कारणं दूरवाण्यः, 3 दूरवाण्यः, जंगम दूरवाण्यः सततं दूरवाण्या आगच्छन्ति। कारणं वर्तमानपत्रेषु अपि पत्रकाराणां धन्यवादः, पत्रकारोने खूब खूब धन्यवाद। एमणे आ नोंध लीधी। सामान्य कार्यक्रम पूरो थाय पछी नोंध लेवाय, पण आ कार्यक्रमમાં ईश्वरः सर्वेभ्यः शक्तिं प्रदर्शयति। अने 70 થી વધારે शिक्षको आ कार्यक्रमમાં જોડાયા। भवन्तः जानन्ति संस्कृत संभाषण कौशलम, संस्कृत संभाषण शिक्षणम एकम कौशलम अस्ति। गम्य ते शिक्षको न चाली शके। उत्तमाः शिक्षकाः अपेक्षिताः। 70 शिक्षकाः प्राप्ताः। वयं 10 दिनं यावत् सर्वत्र संपर्कं कृतवन्तः। जनाः अतीव प्रभाविताः, उत्सुकाः। अस्माभिः सन्तोषः प्राप्तः। लोग तो पढ़ना चाहते हैं, अस्माकं शक्ति कथम अस्ति, वयं कथं कर्तुं शक्नुमः। एतस्मिन् प्रसंगे अत्र उपस्थितानां सर्वेषाम् अहम् एकवारं ऋणं स्वीकरोमि। अपरञ्च डिसेम्बर् मासे अस्माकं लक्ष्यम् अस्ति, पूर्वं चिन्तितम् आसीत्
1,50,000 2,000 महासम्मेलने एकत्रिताः भवन्तु, किन्तु 1,000 जनाः तु इदानीमेव सन्ति, तर्हि अस्माकं लक्ष्यमस्ति न्यूनातिन्यूनं 5,000 जनाः तत्र संस्कृतसम्मेलनं प्रति आगच्छन्तु। अत्र भवतां सहयोगः अपेक्षितः अस्ति। एषः आरम्भः अस्ति। संस्कृतभारती संयोजिका अस्ति। यत्र कुत्रापि संस्कृतं पठितुम् इच्छन्ति कृपया स्मरन्तु, सम्पर्कं कुर्वन्तु। वयम् अवश्यं व्यवस्थां कर्तुं प्रयत्नं करिष्यामः। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। अधुना पुस्तकलोकार्पणस्य कार्यक्रमः भवति। सर्वप्रथमम् अहम् आह्वयामि वडोदरा महानगरसंयोजकं दर्शन महोदयं। सः पुस्तकस्य परिचयं ददाति, लोकार्पणं च कारयति। नमस्कार। पत्राचार द्वारा संस्कृतं नूतनं पुस्तकं नूतनविचारः। अद्य लोकार्पणम् इत्युक्ते नूतनरीत्या किमपि वयं द्रष्टुं शक्नुमः तादृशं पुस्तकं। तत्र भवन्तः गृहे उपविश्य यथा अस्माभिः सम्भाषणशिबिराणाम् आयोजनं कृतं, कुत्र तर्हि भवतां गृहे कृतं। पुनः तत्र भवतां गृहे यथा समये भवन्तः उक्तवन्तः रात्रौ वयं पठितुम् इच्छामः, अस्तु चलतु संस्कृतशिक्षकः रात्रौ आगमिष्यति, तदनुगुणम् एव एतद् पुस्तकम्। इदानीं सम्भाषणशिबिरं पठितं, अग्रे किं करणीयं? तर्हि अग्रे स्वस्य संस्कृतं शुद्धि वा तत्र अग्रे एकः प्रवेशः अभवत्। भवन्तः संस्कृत सम्भाषणशिबिरे आगतवन्तः, पठितवन्तः। इदानीं तावद् ज्ञानं तु भवति यद् अहं वदामि, संस्कृते न वदामि, तत् सर्वं भवन्तः ज्ञातुं शक्नुवन्ति। इदानीम् अग्रे गन्तव्यम्। इदानीं तावद् लक्ष्यं भवेत् कि एकवर्ष अनन्तरम् अहं संस्कृतेन पाठयिष्यामि। तर्हि किं करणीयं? तर्हि एकः अभ्यासक्रमः पत्राचारद्वारा संस्कृतं। तत्र गृहिण्यः, भ्रातराः, बालकाः, युवकाः सर्वे संस्कृतमाध्यमेन पठिष्यन्ति। तत्र पुस्तकं तावद् सरलं यद् पठित्वा एव तत्र शिक्षकस्य आवश्यकता न, वयं स्वयं पठितुं शक्नुमः तादृशं पुस्तकं। तस्य लोकार्पणम् अहं श्री भाग्येश महोदयं निवेदयामि। तादृशं पुस्तकस्य नूतनरीत्या नूतनशैल्या यद् पुस्तकं निर्मितं तस्य लोकार्पणं कुर्यात् इति निवेदयामि। तर्हि तालिकानादेन वयं स्वागतं कुर्मः। एषा योजनायां भवन्तः स्वपञ्जीयनमपि बहिः कारयितुं शक्नुवन्ति कार्यक्रम अनन्तरम्। इदानीं न, कार्यक्रम अनन्तरं भवन्तः पञ्जीयनं कृत्वा स्वयमपि अस्मिन् योजनायां भवितुम् अर्हन्ति। अस्तु। द्वितीयपुस्तकस्य परिचयाय लोकार्पणाय च अहं प्रान्तशिक्षणप्रमुखं श्री गोपालोपाध्याय महोदयं प्रार्थये। नमस्कारः। पुस्तकस्य नाम धातुकोशः, संस्कृतभारती गुजरात प्रकाशनं। सम्पादकस्य नाम मान्यवरः सतीश गज्जर महोदयः। अस्मिन् पुस्तके 451 धातवः निर्दिष्टाः सन्ति। तत्र पुस्तकस्य वैशिष्ट्यम् अर्थात् सर्वेपि धातवः सर्वेषु लकारेषु तेषां सर्वेषां धातूनाम् उल्लेखः अस्ति। विशिष्य कृदन्त, तुमुन्, शत्रु, सानज अनन्तरं तव्यत् अनीयर् रूपाणि अपि तत्र निर्दिष्टानि सन्ति। एषः यः धातुकोशः अस्ति तस्य सम्पादकः सतीश महोदयः। सतीश महोदयेन अद्यावधि 10 विधानि पुस्तकानि सम्पादितानि। महोदयस्य एतत् 11तमं पुस्तकं। सतीश गज्जर महोदयः पूर्णकालिकः कार्यकर्ता अस्ति संस्कृतभारत्याः। अहं मान्यवरं सतीश गज्जर महोदयम् आह्वयामि। तथा च एतस्य पुस्तकस्य लोकार्पणाय मान्यवरं दिनेश कामत महोदयं तथा दिनेश भाई अमीन महोदयम् अपि प्रार्थयामि।
द्वौ मिलित्वा पुस्तकस्य अस्य लोकार्पणं कुर्वन्तु इति वयं सर्वेपि करतलध्वनिना अभिनन्दामः। पुस्तकविषये विशेषं वक्तुमिच्छामि। अद्य स्पेशल् स्कीम् अत्र आयोजितमस्ति। पुस्तकस्य मूल्यं 150 निर्दिष्टं मूल्यं, परन्तु अस्मिन् शुभप्रसङ्गे अस्मिन् कार्यक्रमे एतस्य मूल्यं फक्त आजना दिवसनिमित्तं मूल्यमस्ति ओन्ली 100। धन्यवादः। पुस्तक लोकार्पण कार्यक्रमानन्तरम् अधुना अहं ये मुख्यातिथयः सन्ति तेषाम् उद्बोधनाय प्रार्थये। सर्वप्रथमम् अत्र समुपस्थिताः सन्ति गुजरात् सर्वकारस्य क्रीडा युव सांस्कृतिक प्रवृत्ति विभागस्य सचिवाः अत्र उपस्थिताः सन्ति, तथा अत्र उपस्थिताः सन्ति दिनेश भाई कामत महोदयः, दिनेश भाई अमीन महोदयः। सर्वप्रथमम् अहं प्रार्थये मुख्य वक्तारं मुख्य भाषणाय आदरणीयाः अत्र विद्यन्ते श्री दिनेश कामत महोदयाः। एते अखिल भारतीय संगठन मंत्रिणः सन्ति संस्कृत भारत्याः। अहम् एतान् प्रार्थये ते मुख्य उद्बोधनं प्रस्तुवन्तु।